तदा सिद्ध्यर्थम् उद्योगद्वारे व्यापारद्वारे व्यवसायद्वारे अति उन्नत लाभकर सिद्ध्यर्थं कुटुम्बेषु अतिशीघ्रमेव विवाह शुभनिगழ்ச்சி प्राप्तफल सिद्ध्यर्थं धान्यं धनं कुटुम्बपुत्रलाभं शतसंवत्सरं दीर्घमायुः दीर्घ आयुष्यमस्तु इति मङ्गलकर महास्वाति नक्षत्र गुरुपादुका पूजा मध्ये आरंभ करिष्ये। सर्वेभ्यो देवताभ्यो नमः। सर्वेभ्यो देवतामूर्तये नमो नमः। ओं गां आधारशक्तये नमः। ओं गां अनन्ताय नमः। ओं गां धर्माय नमः। ओं गां ज्ञानाय नमः। ओं गां वैराग्याय नमः। ओं गां ऐश्वर्याय नमः। ओं पद्मासनाय नमः। पद्मशोपरि ओं शिवाय नमः। ओं महेश्वराय नमः। ओं शम्भवे नमः। ओं विनायकिने नमः। ओं शशिशेखराय नमः। ओं वामदेवाय नमः। ओं विरूपाक्षाय नमः। ओं कवर्दिनये नमः। ओं नीललोहिताय नमः। ओं शङ्कराय नमः। ओं शूलपाणये नमः। ओं खट्वाङ्गिने नमः। ओं शुभुष्ठाय नमः। अम्बिकानाथाय नमः। श्रीकण्ठाय नमः। भस्मोधूलितविग्रहाय नमः। सामप्रियाय नमः। शाश्वताय नमः। सुरमयाय नमः। सोमसूर्याग्निलोचनाय नमः। त्रिमूर्तये नमः। भवाय नमः। सर्वाय नमः। देवाय नमः। वृषाङ्काय नमः। वृषभारूढाय नमः। कालकालाय नमः। मृत्युञ्जयाय नमः। सूक्ष्मगुरवे नमः। सुदिनाय नमः। रक्तोद्बलविमर्दनाय नमः। सुररक्षकाय नमः। सुरपूजिताय नमः। देवदेवाय नमः। अव्याजकरुणामूर्तये नमः। परात्पराय नमः। परानिष्ठाय नमः। ईशानमूर्ताय नमः। तत्पुरुषवक्त्राय नमः। अहोरहृदयाय नमः। वामदेवाय नमः। सत्योजातमूर्तये नमः। हृदयाय नमः। शिरसये नमः। शिवाय नमः। कवचाय नमः। नेत्रेभ्यो नमः। अस्त्राय नमो मङ्गल योगिराम सुरत्मार स्वामिने नमो नमः। योगिराम सुरत्मार स्वामी मूर्तये नमो नमः। नानाविध परिमलपत्र मन्त्रपुष्पाञ्जलिं समर्पयामि। ओं ओं सत्योजातं प्रपद्यामि। सत्योजाताय वै नमो नमः। भवे भवेनाधिभवे भवस्यमाय भवोद्भवाय ते नमो नमः। वामदेवाय नमो श्रेष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमो कालाय नमो बलविहरणाय नमो बलविहरणाय नमो बलाय नमो बलप्रदमनाय नमो सर्वभूतदमनाय नमो मनोन्मनाय ते नमो नमः। अघोरेभ्यो दघोरेभ्यो दघोरघोरजलेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवमेऽस्तु सदा शिवं। तन्मकेशाय विद्महे वाक्यशुद्धाय धीमहि तन्नो शिवः प्रचोदयात्। योगीश्वराय विद्महे सुरकुमाराय धीमहि तन्नो रामजी प्रचोदयात्। ओं योगां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वां।